ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಶ್ರೀ ಆದಿತ್ಯ ದೇವರ ಸ್ತೋತ್ರಗಳಲ್ಲಿ ಈ ಸ್ತೋತ್ರ ಸ್ತೋತ್ರ ರತ್ನ. ಹಾಗಾಗಿ ಈ ಸ್ತೋತ್ರದ ಮೂರು ಸಾಲನ್ನು ಇವತ್ತು ನಾವು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ದುರಿತಗಳು ನಾಶವಾಗ್ತವೆ, ಲೋಕರಕ್ಷಣೆ ಆಗ್ತದೆ. ಈ ಮಂತ್ರವು ದೀನರನ್ನು ಉದ್ಧರಿಸುತ್ತದೆ, ಪಾಪನಾಶ ಮಾಡ್ತದೆ, ಜೀವನದ ಕತ್ತಲೆ ದೂರವಾಗ್ತದೆ. ಚಕ್ಷು ಅಂದರೆ ಕಣ್ಣಿನ ದೃಷ್ಟಿಯ ಸಮಸ್ಯೆಯನ್ನು ಕೂಡ ಈ ಮಂತ್ರ ದೂರ ಮಾಡ್ತದೆ ಹಾಗೂ ಇಚ್ಛಿತ ಉದ್ಯೋಗವನ್ನು ಕೊಡ್ತದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಆದಿತ್ಯ ದೇವರ ಬಣ್ಣ ಹೇಗಿರ್ತದೆ ಅಂತ ತಿಳ್ಕೊಳ್ವ. ಯೋಗಿಗಳು ತಮ್ಮ ಜ್ಞಾನಚಕ್ಷುವಿನಿಂದ ಸೂರ್ಯದೇವರನ್ನು ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿ ಎಂದು ಕರೆದಿದ್ದಾರೆ. ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿ ಎಂದರೆ ಆದಿತ್ಯ ದೇವರ ಬಣ್ಣ ಶುದ್ಧ ಬಂಗಾರದಂತೆ ಇದೆ ಎಂದು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಆಂಜನೇಯ ಜಯಂತಿಯನ್ನು ಯಾವ ತಿಥಿಯಂದು ಆಚರಿಸಲಾಗುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಹುಣ್ಣಿಮೆ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶಕೀಲ ಶೆಟ್ಟಿ. ಶಕೀಲ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಈ ಮಂತ್ರವನ್ನು ಬರೆದವರು ಯಾರು? ಎ ಅಪ್ಪಯ್ಯ ದೀಕ್ಷಿತರು, ಬಿ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು, ಸಿ ವಸಿಷ್ಠ ಮುನಿಗಳು, ಡಿ ವಿಶ್ವಾಮಿತ್ರ ಮುನಿಗಳು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಆದಿತ್ಯ ಸ್ತೋತ್ರ ರತ್ನ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಆದಿತ್ಯ ದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपास्तिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः। ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ ಯಸ್ಯೋಪಾಸ್ತಿಃ ಸಮಸ್ತು ದುರಿತಮಪನಯತ್ವರ್ಕಬಿಂಬೆ ಸ್ಥಿತಸ್ಯ ಆದಿತ್ಯೇ ಲೋಕಚಕ್ಷುಷ್ಯ ವಹಿತಮನಸಾಂ ಯೋಗಿನಾಂ ದೃಶ್ಯಮಂತಃ ಸ್ವಚ್ಛ ಸ್ವರ್ಣಾಭಮೂರ್ತಿಂ ವಿದಲಿತ ನಲಿನೋದಾರ ದೃಶ್ಯಾಕ್ಷಿಯುಗ್ಮಂ. यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः। स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः। स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम् यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलित नलिनोदार दृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य। आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छ स्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम्। यस्योपासिः समस्तु दुरितमपनयत्वर्कबिम्बे स्थितस्य।